शिवमल्लस्य कथा। साहसी त्रिविक्रमः पुनरपि वृक्षस्य समीपं गतवान्। वृक्षात् शवम् अवतार्य स्कन्धे संस्थाप्य यथा पूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, अस्मिन् मध्यरात्रसमये हंसतूलिकातल्पे शयनं कृत्वा सुन्दराः स्वप्नाः द्रष्टव्याः आसन् भवता। किन्तु भवान् श्मशानरक्षकः इव अत्र अटन् अस्ति इति यत् सा विधिलीला इत्येव चिन्तयामि अहम्। सुन्दरी स्त्री प्राप्तव्या, अपारसुवर्णराशिः प्राप्तव्यः इति मानवः सदा चिन्तयति। किन्तु भवतः व्यवहारेण अहं तर्कयामि यत् भवान् कस्याचित् स्त्रियाः हृदयं जेतुं तस्याः अनुरागं प्राप्तुं च प्रयतमानः अस्ति इति। भवतः व्यवहारः समीचीनः एव स्यात् नाम, किन्तु एतावत्या सहनया श्रद्धया च कार्यं कुर्वन् भवान् अन्तिमक्षणे शिवमल्लः इव अविवेकेन व्यवहरन् आत्मना परिश्रमणे साधितं फलम् अपि अन्यस्मै दद्यात् इति मम सन्देहः। भवती विवेकं जागरयितुम् अहं शिवमल्लस्य कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। पूर्वं राजा विजयसेनः आनन्दपुरं पालयति स्म। सः सहृदयः समर्थः च राजा। आनन्दपुरस्य पश्चिमदिशि अरण्यम् अस्ति। तत्र आदिवासिनः निवसन्ति स्म। युद्धसमये आदिवासिनः विजयसेनस्य साहाय्यम् आचरन्ति स्म। शम्भुनाथः आदिवासिनां नायकः। तस्य पुत्रः शिवमल्लः। शिवमल्लः धनुर्विद्यानिपुणः। सः वेगेन धावन्तं हरिणं व्याघ्रं वा क्षणाभ्यन्तरे मारयितुं समर्थः आसीत्। कैवल्यपुरम् आनन्दपुरस्य प्रतिवेशी राज्यम्। तत्रत्यः राजा धीरसेनः विजयसेनस्य सामन्तराजः आसीत्। धीरसेनस्य पुत्री लीलावती कदाचित् सखीभिः सह विहारार्थं वनं गतवती। आदिवासिनां वसतिप्रदेशमार्गेण सा रथेन यदा गच्छन्ती आसीत्, तदा कस्मिंश्चित् आम्रवृक्षे स्थितः महान् अजगरः तां खादितुं मुखं व्यादाय आगतवान्। एतस्मात् नितरां भीता लीलावती रथात् अधः उपलुप्य रक्षन्तु इति आक्रोशनं कुर्वती धावितवती। तस्मिन् एव समये मृगयार्थं तं प्रदेशम् आगतः विजयसेनः भीतायाः लीलावत्याः ध्वनिं श्रुत्वा अश्वारूढः सन् वेगेन तत्र आगतवान्। तत्रत्यं दृश्यं दृष्ट्वा विमूढः जातः च। बाणप्रयोगेन अजगरं मारयितुं शक्यते, किन्तु बाणः लक्ष्यच्युतः सन् लीलावत्याः उपरि पतति चेत् महान् अनर्थः स्यात् इति यावत् विजयसेनः चिन्ताकुलः आसीत्, तावता तत्र आगतः शिवमल्लः तूणीरात् बाणं निष्कास्य अजगरं लक्ष्यीकृत्य प्रयुक्तवान् एव। बाणेन शिरसि ताडितः अजगरः अपरक्षणे एव मृतः अभवत्। लीलावती रक्षिता अभवत्। अनन्तरं शिवमल्लः लीलावत्याः समीपं गतवान्। सा तं कृतज्ञताभावेन पश्यन्ती, मम नाम लीलावती। अहं कैवल्यपुरस्य राजकुमारी अस्मि। भवतः साहाय्यात् अहं रक्षिता अभवम्। अहं कृतज्ञा अस्मि। मम तृप्त्यर्थम् एतं रत्नहारं स्वीकरोतु इति वदन्ती स्वकण्ठे विद्यमानं हारं निष्कास्य शिवमल्लाय दत्तवती। हारं स्वीकृत्य तदेकदृष्ट्या पश्यन्तं शिवमल्लं युवराज्ञी लीलावती मन्दहासपूर्वकम् उक्तवती, विरामकाले कदाचित् राजधानीम् आगच्छतु। भवान् मम अङ्गरक्षकः भवतु इति मम इच्छा। यदि भवता अनुमन्यते तर्हि एतं विषयम् अहं पितरं निवेदयिष्यामि इति। लीलावती शिवमल्लयोः संलापदृश्यं दृष्टवान् विजयसेनः ईर्ष्यया तप्तः अभवत्।
राजकुमारी सकृत्वा मां न दृष्टवती इति चिन्तयतः तस्य महान् खेदः अभवत्। अतः अनुक्षणम् एव विजयसेनः राजधानीं गतवान्। सुन्दरीं लीलावतीम् एव सदा चिन्तयति स्म विजयसेनः। लीलावत्या विना जीवनम् एव निरर्थकम्। सा तु मम समान्तरराज्यस्य पुत्री। अतः मया सह परिणयं सा अवश्यम् अङ्गीकरिष्यति एव। यदि न अङ्गीकरोति तर्हि तस्य कारणं शिवमल्लः एव इति चिन्तितवान् विजयसेनः। तेषु एव दिनेषु गुप्तचराणां द्वारा तेन ज्ञातं यत् शिवमल्लः राजकुमार्याः लीलावत्याः अङ्गरक्षकत्वेन नियुक्तः अस्ति इति। इतः परं यदि विलम्बः क्रियते तर्हि लीलावती मया न प्राप्येत इति विचिन्त्य विजयसेनः राज्ञे धीरसेनाय पत्रमेकं लिखितवान्। पत्रे सः एवं लिखितवान्: भवतः पुत्रीं लीलावतीम् अहं परिणेतुम् इच्छामि। अतः यावत् शीघ्रं मया सह तस्याः विवाहं निर्वर्तयतु। एतद् भवता न अनुमन्यते चेत् कैवल्यपुरं जित्वा वा अहं भवतः पुत्रीं परिणयेयम् इति। अनन्तरं भटद्वारा तत्पत्रं धीरसेनाय प्रेषितवान् सः। पत्रं पठितवतः धीरसेनस्य महान् आनन्दः जातः। सः पत्रं पुत्र्यै लीलावत्यै यच्छन् उक्तवान्: वत्से, महाराजः विजयसेनः भवतीं परिणेतुम् इच्छति। भवती भाग्यवती इति। किन्तु पत्रं पठितवत्याः लीलावत्याः मुखं कोपाविष्टं जातम्। क्षणकालं मौनं स्थित्वा सा पितरम् उक्तवती: तात, एतस्मात् पत्रात् ज्ञायते यत् मयि तस्य अनुरागः नास्ति इति। अधिकारः अस्ति इत्यतः सः विजयसेनः अस्माकं विषये दर्पः प्रदर्शयति इति यत् तत् तदीयं गर्वं द्योतयति। एतादृशान् अहङ्कारिणः देवः योग्यं दण्डयति। काले काले सर्वं भविष्यति। अन्ये अपि मत्सदृशाः एव मानवाः। तेषाम् अपि हृदयं, मनः, आत्मा च अस्ति इति यः ज्ञातुं न शक्नोति, तादृशं दुरहङ्कारिणं यदि अहं परिणेष्यामि तर्हि अहं सुखेन न जीविष्यामि इति। अनन्तरं सा विजयसेनाय पत्रमेकं लिखित्वा भटद्वारा प्रेषितवती। पत्रे एवं लिखितम् आसीत्: सद्यः काले मम विवाहचिन्तनं नास्ति, क्षाम्यतु। बलात् अहं परिणीतव्या इति चिन्तनं परित्यजतु। महता सैन्येन भवान् अस्माकं राज्यं जयेत्, तावन्मात्रेण मम हृदयं जेतुं न शक्नोति इति जानातु। सम्यक् विचिन्त्य निर्णयं स्वीकरोतु इति। द्वित्रवारं पत्रं पठितवतः विजयसेनस्य आवेशः किञ्चिदिव शान्तः। परस्परप्रीतिं विना सैन्यबलेन परिणयः उचितः न इति विवेकः तस्मिन् उदितः। पुत्र्या लीलावत्या लिखितं पत्रं पठित्वा विजयसेनः कोपेन मम राज्यस्य उपरि आक्रमणं कुर्यात् इति भीतिः आसीत् धीरसेनस्य। किन्तु द्वित्राः मासाः अतीताः चेदपि तादृशं किमपि न प्रवृत्तम्। एतस्मात् धीरसेनः चिन्तितवान्: विजयसेनः अन्यां काञ्चित् राजकुमारीं परिणयेत् इति। पितुः एतं भावम् अवगत्य लीलावती पितरम् उक्तवती: तात, महच्चिन्तनानुगुणम् एव प्रवृत्तम्। मम पत्रं पठितवान् विजयसेनः मयि दृढानुरागवान् यदि अस्ति तर्हि युद्धप्रयत्नं परित्यजेत् इति मया चिन्तितम् आसीत्। तथैव प्रवृत्तम् इति। कदाचित् लीलावती सायंकालसमये उद्याने विहरन्ती आसीत्। तस्याः अङ्गरक्षकः शिवमल्लः उद्यानस्य द्वारे स्थितवान् आसीत्। उद्याने विहरन्ती लीलावती शुष्कपर्णानां मध्ये सुप्तवतः सर्पस्य उपरि अनवधानात् पदं स्थापितवती। अपरक्षणे एव सर्पः ताम् अदशत्। हा इति क्रन्दन्ती लीलावती भूमौ पतितवती। तत्क्षणं शिवमल्लः तत्र आगत्य
पार्श्वे एव गुल्मसमीपे वेगेन सरन्तं सर्पं दृष्ट्वा खड्गेन तं मारितवान्। लीलावती सर्पेण दष्टा इति ज्ञात्वा राजा राज्ञी लीलावत्याः सख्यः च तत्र आगतवन्तः। तावता शिवमल्लः राजवैद्यम् आनीतवान्। मृतं सर्पं दृष्ट्वा वैद्यः दिग्भ्रान्तः, यतः तां दष्टवान् सर्पः सामान्यः न आसीत्। वैद्यः सर्पेण दर्शे लीलावत्याः पादे किमपि औषधं लेपितवान्। अनन्तरम् उक्तवान्, महाराज, किञ्चित् कालानन्तरं राजकुमारी सचेतना भविष्यति, किन्तु विषप्रभावेन सा शाश्वतम् अन्धा भविष्यति, यतः तां दष्टवान् सर्पः रक्तबीजनामकः महासर्पः। ईशान्यदिशि इतः 500 योजनदूरे रक्तपिपासी नामकः पर्वतः अस्ति। तत्र एव एतादृशाः सर्पाः वसन्ति इति श्रूयते। तादृशः सर्पः अस्माकम् उद्याने प्रत्यक्षः जातः अस्ति इति तु महत् आश्चर्यकरम् इति। तावता सचेतना राजकुमारी लीलावती नेत्रे मार्जयन्ती सगद्गदा उक्तवती, शिवमल्ल, अहं किमपि द्रष्टुं न शक्नोमि, अहम् अन्धा अभवम् इति। एतत् श्रुतवतः शिवमल्लः किमपि उत्तरयितुम् अशक्तः सन् अपराधी इव शिरः अवनमय्य स्थितवान्। राज्ञी पुत्रीम् आलिङ्ग्य उच्चैः रोदनम् आरब्धवती। राजा दुःखं कथञ्चित् निगृहन् वैद्यं पृष्टवान्, राजकुमार्यै दृष्टिदानाय कोऽपि मार्गः एव नास्ति वा इति। तदा राजवैद्यः उक्तवान्, रक्तबीजसर्पेण दष्टानां नष्टदृष्टीनां दृष्टे पुनः प्राप्त्यर्थम् एकः एव मार्गः आयुर्वेदग्रन्थे उक्तः अस्ति। सर्पगन्धिपुष्पेण राजकुमार्याः नेत्रस्पर्शः करणीयः इति। किमर्थं तर्हि विलम्बः? इदानीम् एव तत् कार्यं क्रियताम् इति उक्तवान् राजा। तदा राजवैद्यः आतङ्कमिश्रितस्वरेण उक्तवान्, राजन्, एतत् कार्यं न तावत् सुकरम्। साहसिनः एव एतत् कार्यं कर्तुं समर्थाः, न तु सामान्याः। रक्तपिपासी पर्वतस्य समीपे कालिकालयः अस्ति। आलयस्य पार्श्वे सर्पगन्धिवृक्षः अस्ति। तस्मात् वृक्षात् तत् पुष्पम् आनेतव्यम्। बाल्ये पितामहमुखात् मया श्रुतम् आसीत् यत् सः सर्पगन्धिवृक्षः 500 वर्षेषु एकवारं पुष्पितः भवति इति। अपि च एकवारम् एव तस्य पुष्पस्य उपयोगः भवति चिकित्सार्थम् इत्यपि मया श्रुतम् आसीत्। सामान्यतः शतपत्परिमितोन्नतं तं महावृक्षं परितः रक्तबीजसर्पाः सदा सञ्चरन्तः भवन्ति। तान् सर्पान् निवार्य तस्य पुष्पस्य आनयनं दुस्साध्यं कार्यम् अस्ति। एतत् श्रुत्वा राजा क्षणं विचिन्त्य, यं वीरः सर्पगन्धिपुष्पम् आनीय राजकुमार्याः दृष्टिदाने उपकारकः भवति, तस्मै वीराय राजकुमारीं दत्त्वा विवाहं निर्वर्तयिष्यामि इति राज्ये सर्वत्र प्रकटनं कुर्वन्तु इति भटान् आज्ञापितवान्। तदा शिवमल्लः, महाराज, अहं सर्पगन्धिपुष्पं सम्पाद्य आगमिष्यामि, कृपया माम् आशिषा अनुगृह्णातु इति उक्तवान्। यशस्वी भव इति आशीर्वादं कृतवान् राजा। शिवमल्लः किञ्चित् उत्तमाश्वम् आरुह्य ततः वायुवेगेन रक्तपिपासा पर्वतस्य दिशि प्रस्थितवान्। एषा वार्ता गुप्तचराणां द्वारा विजयसेनेन ज्ञाता। तत्क्षणम् एव सः अपि सर्पगन्धिपुष्पसम्पादनार्थं ततः प्रस्थितः। शिवमल्लः रात्रौ काश्चन घण्टाः यावत् वृक्षस्य अधः शयनं कृत्वा विश्रान्तिं स्वीकरोति स्म। पुनः दिने प्रयाणम् अनुवर्तयति स्म। 7 दिनानां प्रयाणस्य अनन्तरं सः कालिकालयं प्राप्तवान्। तस्य पार्श्वे एव सर्पगन्धिवृक्षः आसीत्। उन्नतं तं वृक्षं परितः असङ्ख्यायाः सर्पाः सञ्चरन्ति स्म।
वृक्षे अधिकाः शाखाः पर्णानि वा न आसन्। वृक्षस्य अग्रभागे एकम् एव सर्पगन्धिपुष्पं कान्त्या प्रकाशमानम् आसीत्। रक्तबीजसर्पान् निवार्य वृक्षसमीपं गमनम् अशक्यम् इति विचिन्त्य शिवमल्लः तत् पुष्पम् एव लक्ष्यीकृत्य बाणप्रयोगं कृतवान्। पुष्पम् अधः पतितम्। अपरक्षणे एव सर्पाः पुष्पं परितः स्थितवन्तः। तदा किं करणीयम् इति अजानन् शिवमल्लः तथैव स्थितवान्। तावती काले शिवमल्लेन अश्वक्षुरशब्दः श्रुतः। किञ्चित् कालानन्तरम् अश्वारूढः विजयसेनः तत्र आगतवान्। सर्पाणां मध्ये पतितं पुष्पं दृष्ट्वा सः असूयया उक्तवान्, मत्तः पूर्वम् एव आगत्य भवान् पुष्पं पातितवान् खलु इति। भवान् अत्र आगच्छेत् एव इति मया ऊहितम् आसीत्। भवतः आगमनम् उत्तमम् अभवत्। महाराज, पुष्पनिमित्तं वृक्षसमीपं मा गच्छतु भवान्, तत्र अपायः अस्ति इति वदन् शरवेगेन धावन् सर्पगन्धिपुष्पसमीपं गत्वा यावत् पुष्पं स्वीकृतवान् तावता रक्तबीजसर्पाः तं हस्ते दष्टवन्तः। तथापि कथमपि कष्टेन दोलायमानः शिवमल्लः पुष्पं गृहीत्वा विजयसेनसमीपम् आगतवान्। पुष्पं तस्मै दत्त्वा, महाराज, एतेन पुष्पेण राजकुमार्याः अन्धत्वं निवार्य तां परिणीय सुखेन जीवतु इति वदन् विषप्रभावात् मूर्छां गतः पतितः च। किञ्चित् कालानन्तरं शिवमल्लः यद्यपि सचेतनः जातः किन्तु अन्धः जातः आसीत्। विजयसेनः शिवमल्लम् आलिङ्ग्य, शिवमल्ल, भवतः त्यागः अपूर्वः। भवन्तम् अन्यथा चिन्तितवन्तं मां क्षाम्यतु। मम आस्थाने न केवलम् आयुर्वेदपण्डिताः अपि तु अनेके वैद्यशास्त्रनिपुणाः सन्ति। रक्तबीजसर्पदंशनस्य निवारकाणि औषधानि अन्यानि अपि स्युः इति मम विश्वासः। तैः औषधैः भवतः अन्धत्वं निवारयिष्यामि इति वदन् शिवमल्लं स्वस्य अश्वस्य उपरि उपवेश्य तं राजधानीं नीतवान्। वेतालः एवं कथां समाप्य अवदत्, राजन्, शिवमल्लस्य व्यवहारः असहजः इति भासते खलु। राजकुमारी लीलावती परिणीतव्या इत्येव सः धीरसेनस्य आस्थानं प्रविष्टवान्। एवं सति सर्पगन्धिपुष्पं सम्पादितवता तेन राजकुमारी परिणीतव्या आसीत्। तादृशः सः स्वयम् अन्धः सन् सर्पगन्धिपुष्पं विजयसेनाय दत्तवान् यत् तत् तस्य मूर्खत्वं खलु द्योतयति। विजयसेनस्य आगमनपर्यन्तम् अपि शिवमल्लः सर्पाणां मध्यतः पुष्पम् आनेतुं किमर्थं न उद्युक्तः। भवान् पुष्पसमीपं मा गच्छतु इति शिवमल्लः विजयसेनम् उक्तवान्। एतत् शिवमल्लस्य सङ्कुचितमनोभावं सूचयति। तादृशम् अपि विजयसेनः प्रशंसते। एतत् आश्चर्यं जनयति खलु। आरम्भदिनेषु विजयसेनस्य चिन्तनम् आसीत् यत् बलात् वा राजकुमारी परिणीतव्या इति, किन्तु तया प्रेषितस्य पत्रस्य पठनस्य अनन्तरं तस्य व्यवहारः अन्यथा एव अभवत्। एतत् विचित्रम् इव भासते खलु। एवं तर्हि लीलावत्यां विजयसेनस्य अनुरागः नास्ति इति स्पष्टम् अभवत्। तर्हि सः सर्पगन्धिपुष्पनिमित्तं किमर्थं यत्नं कृतवान्? शिवमल्लविषयिकया असूयया वा? एतेषां सन्देहानां समाधानं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रदा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्। शिवमल्लः राजकुमार्याः निमित्तम् आस्थानं न प्रविष्टवान्। लीलावत्याः अपि शिवमल्ले अनुरागः न आसीत्। तस्य धनुर्विद्यानैपुण्यम् इष्टवती आसीत् लीलावती। सा स्वाभिमानिनी, अतः एव अधिकारमदेन बलात् परिणेतुम् उद्युक्तम् अपि
विजयसेनं पत्रद्वारा जागरितवती, तस्मिन् विवेकम् उत्पादितवती च। सर्पगन्धिपुष्पनिमित्तं विजयसेनः प्रयत्नं कृतवान् यत् तत् लीलावती विषयकानुरागस्य साक्षीभूतम् अस्ति। शिवमल्लः बाणप्रयोगेन सर्पगन्धिपुष्पम् अधः पतितवान्, किन्तु ततः पुष्पस्य आनयनं सुलभं न आसीत्। सर्पाणां दशनात् यदि अहम् अन्धः भविष्यामि तर्हि तत् पुष्पं राजकुमार्याः समीपं कः नयेत् इति चिन्ता आसीत् शिवमल्लस्य। विजयसेनः एतदर्थम् आगच्छेत् एव इति सः जानाति स्म। अतः एव सः विजयसेनस्य आगमनपर्यन्तम् अपि पुष्पस्य आनयनार्थं न उद्युक्तः। विजयसेनः सर्पैः दष्टः न भवेत् इति विचिन्त्य पुष्पार्थं गच्छन्तं तं शिवमल्लः निवारितवान्। कर्तव्योन्मुखस्य शिवमल्लस्य त्यागमनोभावं ज्ञात्वा विजयसेनः पूर्वम् अन्यथा चिन्तितम् आसीत् यत् अर्थं पश्चात्तापम् अनुभूतवान्, अपि च तं श्लाघितवान् इति। एवं वदतः राज्ञः मौनभङ्गः यदा जातः तदा शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथापूर्वं वृक्षस्य शाखाम् अवलम्बितवान्।